नमस्कार, स्वागतम अत्र भवताम सर्वेषाम अस्मिन् संस्कृत वार्ता प्रसारणे। अहमस्मि सुनील जोशी। संप्रति अद्यतन वार्ताः। प्रधानमंत्री श्री नरेन्द्र मोदी चीन, मंगोलिया, दक्षिण कोरिया इति देशत्रयस्य यात्रायाः प्रथम चरणे चीन देशस्य शियन नगरम् अवाप्तोस्ति। विमानपत्तने प्रधानमन्त्रिणः भव्यं स्वागतं विहितम्। त्रयाणां देशानां यात्रायां प्रधानमंत्री दक्षिण कोरियां चीनं प्रति तु गमिष्यति एव, परं तस्य यात्रायाः अन्तिमं लक्ष्यं चीन एव वर्तते। मन्यते यत् प्रधानमन्त्रिणः चीन यात्रावधौ उभयोर्देशयोर्मध्ये कानिचित् महत्वाधायि सन्धिपत्रकाणि हस्ताक्षरिष्यन्ते। प्रधानमन्त्री चीनदेशस्य राष्ट्रपतये शी जिनपिंग महोदयाय बोधिवृक्षं समर्पयिष्यति। शियन यात्रायाः अनन्तरं प्रधानमन्त्री बीजिंग नगरं गमिष्यति, यत्र असौ तद्देशीयेन प्रधानमन्त्रिणा ली की कियांग महोदयेन साकं मन्त्रणां विधास्यति। राजधानी बीजिंगतः प्रधानमन्त्री श्री मोदी शंघाई नगरं गमिष्यति, यत्रासौ समायोजिते एकस्मिन् कार्यक्रमे भागं ग्रहीष्यति। बुधवासरे संसदः आयव्यय विवरण सत्रं परिणतिं गतम्। यद्यपि सत्रस्य द्वितीयं चरणं राजनीतिक दृशा कोलाहलयुतमासीत्, सत्रस्य प्रथमं द्वितीयं च चरणं कार्यजात दृष्टया महत्वाधायी आसीत्। आयव्यय विवरण सत्रेस्मिन् चतुर्विंशति विधेयकानि अभ्युपगतानि। सत्रावसान दिवसे अवैध धन विधेयकं निर्माणि विधेयकञ्च अभ्युपगतौ। फेब्रुवरी मासस्य त्रयोविंशति तिथौ समारब्धं सत्रमिदं ह्यो बुधवासरे समाप्तिं गतम्। राष्ट्रे अवैध धनार्जनं निरोद्धुं केन्द्रीय मन्त्रिमण्डलेन नूतनमिदं बेनामी आहरण विधेयकं स्वीकृतम्। यत् हि नियमहन्त्रीणां कृते कठोरतरं भविष्यति। विधेहे उल्लंघने सति शुल्कदण्डेन साकं कारावासस्य प्रावधानमस्ति। गंगा नद्याः परिमार्जन दिशायां महत्वपूर्णं पदन्यासं विदधता केन्द्र प्रशासनेन 20,000 कोटि रूप्यकाणां नमामि गंगे इति परियोजनायै स्वीकृतिः प्रदत्तास्ति। अस्याः परियोजनायाः अन्तर्गतं आगामिषु 5 वर्षेषु गंगा नद्याः स्वच्छीकरणं विधास्यते। राष्ट्रे वित्तितायाः अवसरं समुत्पादयितुं केन्द्र प्रशासनं मेक इन इंडिया इत्यनेन साकमेव स्किल इंडिया इति प्रतिव्यक्ति कौशलं प्रदातुं लक्ष्यत्वेन कार्यक्रमान् प्रवर्तयितुं सन्नद्धमस्ति। सौराष्ट्रस्य मोरबी उपनगरे महिला सशक्तीकरणस्य अद्भुत प्रारूप मेकेन नगरमिदं एशिया महाद्वीपस्य बृहत्तमं नगरत्वेन परिवर्तितमस्ति। वृत्तमिदं एलईडी प्रकाशोत्पादनस्य वर्तते। गुजरातस्य मोरबी नगरात् अजय मिश्रस्य विवरणम् इदम्। एशिया महाद्वीपस्य एलईडी घटिकायन्त्रस्य विहत्तमस्य समवायस्य जीवनरेखा कुशल महिला कार्यबलं वर्तते, यत् गुजरातस्य मोरबी इति लघुनगरस्य ग्रामेभ्यः स्वीयाय जीवनाय नूतन दिशा प्रदानेन साकमेव स्किल इंडिया इत्यस्य सशक्तं प्रारूपमेकं वर्तते। अर्धसंचालक संयोजनात् पुटकीकरणस्य निर्माणस्य च कार्यम् अत्यन्तं नैपुण्यं कुर्वन्ति एताः महिलाः। अस्य उदाहरणं भवतः पुरतो वर्तते। कार्येषु मनोयोगः एतादृशो वर्तते यत् चतुर्दिक स्थितानां चित्रग्राही यन्त्राणां न कापि चिन्ता। ऐकाग्र्यमीदृशं यत् स्वयं एलईडी घटिका यन्त्रमपि तासां समयानुपालनस्य दासत्वं गृह्णाति। 8 लड़कियों से शुरू हुआ यह सफर आज अष्टाभिः बालिकाभिः समारब्धा यात्रेयम् अद्य 8,000 बालिकाः यावत् अवाप्ता। कथा इयं केवलं एकस्याः निर्माण्याः वर्तते, परं यदि प्रारूपस्य विषये कथनीयं तर्हि अनेकेन प्रारूपेण अनया निर्माण्या अशेषं हि मोरबी नगरं एकेन एतादृशेन प्रारूपत्वेन परिवर्तितमस्ति यत्र बालिकाः राज्यस्य विकासे महत्वाधायि भूमिकां निर्वोढुं पारयन्ति। कहानी में देखने को
मिलता है। हम लोगों ने अस्माभिः दृष्टम् यत् पुरुष कर्मकराणाम् अपेक्षया महिला कर्मकरासु कौशलम् समधिकम् दृश्यते, तस्याम् कार्यपालन दक्षता अतीव शोभनतरा भवति, तासाम् कार्योत्पादिका शक्तिरपि विशिष्टा एव परिलक्ष्यते। मोरबीति लघुनगरस्य टाइम सिटी इत्यस्मिन् परिवर्तनानन्तरं साम्प्रतं मेक इन इंडिया इत्यस्यान्तर्गतं क्रमोयम् एलईडी प्रकाशस्य वर्तते। भ्राता जयसुखः देशे एलईडी प्रकाशस्य क्रान्तिः जगति सर्वप्रथमं आनीतवान् इत्यसौ दार्ढ्येन प्रतिपादयति। असौ मेक इन इंडिया इत्यस्य अन्तर्गतं कोरिया जापान देशाभ्यां साकं प्राविधिक साहाय्याय कार्यं करोति। मेक इन इंडिया इत्येतदन्तर्गतं साम्प्रतं प्रशासनस्य प्रयासः राष्ट्रे शिलातैल विरहितानां यानानां परिचालनं विवर्धयितुं वर्तते। आयव्यय विवरणे एतदर्थं प्रतिशतं विंशतिं यावत् साहाय्य राशिः प्रदत्तः। संभावना वर्तते यत् अस्मिन्नपि क्षेत्रे प्रथमं स्थानं गुजरातस्य एव भविता। अनेन सहैव सम्पन्नताम् आप्नोति संस्कृतवार्ता प्रसारणमेतत्। श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत् तावत् शुभम् मङ्गलम्।